हरि ओम्। एतत् व्याख्यानम् एतत् भारतीयविचारधारा इति पाठ्यक्रमे उपरि अस्ति। अस्मिन् पाठ्यक्रमे मुख्यतः भारतीयविचारधारायां किं प्रमुखाः विषयाः सन्ति तेषाम् उल्लेखनमस्ति। यथा न्यायवैशेषिक अनुसारेण किं किम् अस्ति, सांख्या दर्शनं किमस्ति, मीमांसा दर्शनं किमस्ति, भिन्नभिन्नदर्शनानि कथं किं किं विशेषाः सन्ति तेषां मध्ये समानं किं किम् अस्ति, वेदान्तस्य दर्शनं किमस्ति एतदपि परिचयः अस्ति। तदानीं मुख्यांशः अस्ति अत्र पाश्चात्य देशः कथं भाषां पश्यति तथा वयं कथं भाषां दर्शयामः। न्यायमध्ये प्राचीनन्यायं कथमासीत्, तस्य तस्य वर्धनं कथम् अभवत् नवीनन्यायमध्ये। तदनन्तरं सांख्यकारिका, शब्दप्रमाणं किमस्ति, बुद्धि किमस्ति, मनः किमस्ति, आत्मा किमस्ति, एतत् सर्वं न्यायानुसारेण किं किमस्ति। यतोहि न्यायस्य व्याप्तिः बहु अधिकमस्ति, अतः न्यायस्य चर्चा बहु अधिकमस्ति अत्र। तदनन्तरं 12 इति विषयात् सर्वम् एतत् मीमांसायाः विवरणमस्ति। किं किम् आक्षेपाः सन्ति नास्तिकेभ्यः मीमांसा उपरि, वेदमुपरि, एतद् निरूपणं। विधिवाक्यानि किं सन्ति वेदे, एतत् सर्वं मीमांसानुसारेण विवरणं कृतं। प्रथमः व्याख्यानं मध्ये किमपि विशेषं नास्ति। आम्, अस्मिन् व्याख्याने एतद् विषयाः सन्ति। संवादः किमस्ति, विसंवादः किमस्ति। संवादः किमस्ति, यथा एकः जनः द्वितीयं जनं किञ्चित् वदति, यदि द्वितीयः जनः सम्यक्तया अवगच्छति यत् प्रथमः जनः उक्तः, प्रथमेन जनेन उक्तं, तर्हि तदस्ति संवादः। यदि प्रथमः जनः किमपि अन्यत् वदति, द्वितीयः जनः किमपि अन्यत् अवगच्छति, तर्हि विसंवादः अस्ति। संवादः भवेत् इति प्रयत्नमस्ति सर्वदा। यथा अस्माकं पूर्वजाः ते यत् लिखितं तदेव मया अस्माभिः अवगन्तव्यं। तर्हि कथम् एतत् सम्भवति, तर्हि वयं तर्हि यत् ते लिखितं, यथा वेदे यत् लिखितं तत् तथैव अस्माभिः अवगन्तव्यम् इति कारणात् 6 वेदाङ्गानि सन्ति। तेषाम् अर्थं न परिवर्तनीयम् इति कारणात् संवादः भवेत्, विसंवादः कदापि न भवेत् इति सर्वदा प्रयासः अस्ति। अत्र अस्माभिः परम्परा मध्ये सर्वदा एतत् प्रयासं भवति, संवादः भवेत् सर्वदा। एतत् संवादः जल्पवितण्ड तादृशः नास्ति। संवादः अस्ति यत् प्रथमः वदति तत् द्वितीयः स्पष्टतया अवगच्छति, विना कोऽपि भेदेन समानमेव अवगच्छति। अधिकरणस्य एतत् अग्रे पश्यामः।
पदवाक्यप्रमाणज्ञः कः अस्ति इति एकः प्रश्नः अस्ति। यः पदवाक्यप्रमाणज्ञः अस्ति सः एव विद्वान् अस्ति अस्माकं परम्परायाम्। अस्य अर्थः किमस्ति? यः पदवाक्यप्रमाणज्ञ, ज्ञ इत्युक्ते ज्ञानी, यः पदमपि जानाति, वाक्यमपि जानाति, प्रमाणमपि जानाति, सः अस्ति पदवाक्यप्रमाणज्ञ। पद इत्युक्ते शब्द, यस्य समीपे शब्दानां ज्ञानमस्ति। शब्दस्य ज्ञानाय वयं शिक्षा पठनीयम्, अस्माभिः शिक्षा पठनीया, व्याकरणं पठनीयं तथा निरुक्तं पठनीयं। वाक्यस्य ज्ञानाय अस्माभिः मीमांसा पठनीयं। प्रमाणस्य ज्ञानाय वयं न्यायवैशेषिक इत्यादि पठनीयं। तदेव वयम् अन्ततो गत्वा विद्वानः भवति इति समानः परिचयः अस्ति। तदा एतद् लेक्चर् अस्ति दर्शनविषये, एतद् व्याख्यानमस्ति। अत्र आचार्यः वदति बहु बृहत् अस्ति दर्शनानि भारते, यथा वेदान्तस्य अपि बहु शाखाः विशाखाः भवन्ति। यथा वेदान्तस्य एकः शाखा अस्ति अद्वैत, द्वितीय अस्ति द्वैत, तृतीय अस्ति विशिष्टाद्वैत, भेदाभेद, अचिन्त्य भेदाभेद। अद्वैत मध्ये अनेकाः सन्ति: शंकराद्वैत, शुद्धाद्वैत, शब्दाद्वैत, शिवाद्वैत ऑफ काश्मीर। तर्हि कथम् एतादृश बृहत् दर्शनानि आगच्छन् तस्मिन् विषये अस्ति। यथा अस्माकं विश्वदर्शनमस्ति तथैव भिन्नभिन्नदर्शनानि आगच्छन्ति। वयं कथं विश्वं पश्यामः एतदुपरि निर्भरं करोति अस्माकं दर्शनं किं भवति। तर्हि दर्शनः कथं आगच्छति इति प्रश्नः अस्ति। तर्हि अत्र किमस्ति, प्रथमतः वयं जगत् पश्यामः, तथा च यत् अस्माकं पूर्वजाः पूर्वे अस्मान् उक्तं तदेव स्मरामः, तदस्ति श्रवणं। सामान्यज्ञानम् एकत्रीकुर्मः। एतत् प्रथमः स्तरः अस्ति दर्शननिर्माणाय। द्वितीयः स्तरः अस्ति दर्शननिर्माणाय मननं। यत् अस्माभिः ज्ञातं तस्मिन् उपरि मननं भवति। तदनन्तरम् अस्ति निदिध्यास। तस्मिन् यत् वयम् अवगतं तस्मिन् मध्ये बहु शोधनं करणीयं। तदनन्तरं दर्शनम् आगच्छति। तथैव ये शंकराद्वैत अस्ति, ते भिन्नं मतं, तेषां प्रति भिन्नं मतम् आगतं। वस्तुतः ते वेदान्तेव पठति। यः वल्लभाः अनुयायिनः सन्ति तेषां तस्मै कृते भिन्नं दर्शनम् आगतं। यतोहि यदा ते बहु डीप् निधिध्यासं करोति तर्हि भिन्नदर्शनानि आगच्छन्ति। इदानीं भारतस्य मूलः, विद्यायाः मूलं किम् अस्ति? तदस्ति वेदः। वेदः मूलम् अस्ति। वेदः केवलम् एकः ज्ञानस्तोत्रं नास्ति, परन्तु तस्य अन्वयः अपि करणीयम्। अस्माकं जीवनमध्ये
इदानीं वयं किं कुर्मः, बहूनि दर्शनानि सन्ति, तेषां वयं भागं कुर्मः, चत्वारः भागः कुर्मः। मुख्यतः सर्वे दर्शनानि एतत् चत्वारौ भागेषु एकस्मिन् भागे आगच्छन्ति। प्रथमः भागः अस्ति एकतत्वेन अनेकाः तत्त्वानि आगच्छन्ति इति प्रथमः दर्शनस्य प्रकारः। अत्र प्लस् इत्युक्ते सत्यं, माइनस् इत्युक्ते असत्यम्। अतः एतस्य अर्थः अस्ति एकः सत्यात् अनेकाः सत्यानि तत्त्वानि आगच्छन्ति। अस्मिन् किमस्ति, एकः ईश्वरः अथवा ब्रह्मः अस्ति, तस्य परिणामं भवति, तस्य चेंज भवति अनेकेषु तत्त्वेषु। द्वितीयः दर्शनस्य प्रकारः अस्ति अनेकात् एकतत्त्वात् अनेकानि तत्त्वानि आगच्छन्ति, परन्तु ते अनेकानि वस्तुतः नास्ति, अतः असत्यमस्ति। एकस्य विवर्त एव अनेकाः तत्त्वानि भवति। एतदस्ति अपरिणामवाद। अस्मिन् भेदः किमस्ति, अस्मिन् वस्तुतः किञ्चित् परिवर्तनं भवति, परन्तु अत्र वस्तुतः किमपि परिवर्तनं न भवति, केवलं परिवर्तनस्य भ्रमः भवति। यथा रज्ज्वां वयं सर्पस्य भ्रमः भवति अस्माकं, तथैव एतत् अस्मिन् अन्तर्गते आगच्छति वेदान्तस्य दर्शनम्। अस्मिन् अन्तरे आगच्छति सांख्यस्य मतम्। एतत् किञ्चित् पुनः दर्शनीयम्। अस्मिन् अन्तरे किम् आगच्छति अहं निश्चयेन न वक्तुं शक्नोमि, किञ्चित् अनन्तरं पश्यामः। परन्तु अस्मिन् अन्तरे तु वेदान्तः आगच्छति निश्चयेन। तृतीयः अस्ति एकः तत्त्वात् अनेकाः तत्त्वानि आगच्छन्ति। ते अनेकाः तत्त्वानि सत्यम् अस्ति, परन्तु एकः तत्त्वम् असत्यमस्ति। अतः विश्वे बहूनि तत्त्वानि सन्ति। एतेन मतेन अस्मिन् मते मध्ये न्यायवैशेषिकाः आगच्छन्ति। ते वदन्ति सप्तपदार्थाः सन्ति, ते कदापि न अङ्गीकरोति एकः सत्ता अस्ति विश्वस्य। ते सर्वदा वदन्ति बहूनि तत्त्वानि सन्ति, तेभ्यः संसारस्य निर्माणं भवति। तदनन्तरम् आगच्छति एकः तत्त्वात् अनेकाः तत्त्वानि अभवत्, परन्तु अनेकाः तत्त्वानि अपि असत्यम्, एकः तत्त्वानि अपि असत्यम्। अतः न ते आत्मनः सत्तामपि न अङ्गीकरोति, तथा च संसारस्य सत्तापि न अङ्गीकरोति। एतत् बौद्धजनानां मतमस्ति। ते वदन्ति आत्मा अपि एकः ब्रह्म अस्ति, विश्वः अपि एकः ब्रह्म अस्ति, शून्यं केवलं शून्यः एव इति, सर्वं शून्यमस्ति इति। बुद्धजनेषु अपि
भिन्न भिन्न चत्वारि मुख्यतः चत्वारः मताः सन्ति। चत्वारि मताः सन्ति। तस्मिन् इदानीं पाश्चात्यानुसारेण तेषाम् अनुसारेण एतत् मुख्यतः भेदाः सन्ति दर्शनं मध्ये। यथा अस्माकं भारतीये दर्शनेषु एतत् चत्वारः विभागाः सन्ति, तथैव पाश्चात्याम् एते त्रयः विभागाः सन्ति, आइडियलिस्ट, रियलिस्ट, मटीरियलिस्ट। आइडियलिस्ट वदन्ति जगत् केवलम् एकः भ्रमः अस्ति। रियलिस्ट वदन्ति जगत् सत्यमस्ति। तेषां मते यत्किमपि सत्यमस्ति तस्य विवरणं वयं भाषायाः कर्तुं शक्यते। परन्तु आइडियलिस्ट वदन्ति किञ्चित् अस्ति यस्य विवरणं वयं भाषायाः कर्तुं न शक्नुमः। तदनन्तरमस्ति मेटीरियलिस्ट। ते वदन्ति कालदेश मध्ये यः किं परमाणुः अस्ति तदेव सत्यमस्ति, तस्मिन् अग्रे किमपि नास्ति। रियलिस्ट वदन्ति किञ्चित् अन्तर्जगत् अपि अस्ति, यथा सुखदुःखं ज्ञानम् इत्यादिः अपि अस्ति। परन्तु ते वदन्ति केवलं यत् पदार्थः, केवलं यत् द्रव्यम् अस्ति, परमाणुः अस्ति, यत् दृश्यते तदेव सत्यं, यत् न दृश्यते तत् सत्यं नास्ति इति। तदनन्तरम् आगच्छति वेदान्तस्य दर्शनस्य परिचयः। तर्हि अस्मिन् एकः तत्त्वात् अनेकानि तत्त्वानि भवन्ति इति अस्मिन् मते मध्ये वल्लभस्य शुद्धाद्वैत अपि आगच्छति। शङ्करः तु वदति परिणामं न भवति, केवलं विवर्तनमस्ति। परन्तु एषः वदति वस्तुतः ब्रह्म भिन्नेषु पदार्थेषु मध्ये तस्य परिवर्तनं भवति। आम्, शङ्करं वदति ब्रह्म निर्गुणमस्ति, अपरिणामी अस्ति, तस्य परिणामः भवितुं न शक्यते। तदनन्तरम् आगच्छति एकतत्त्वात् अनेकानि तत्त्वानि। एकः तत्त्वः कदापि न भवति। अत्र ईश्वरः रचयिता अस्ति, कर्ता अस्ति। तथा परमाणुः भिन्नभिन्नपरमाणवः सन्ति, तेषाम् उपयोगं कृत्वा सः विश्वं निर्माति। ईश्वरेषु एतानि गुणाः सन्ति। ज्ञानमस्ति, इच्छा अस्ति, कृतिः अस्ति। सः जगन्निर्माणं कर्तुं शक्यते, तस्मिन् मध्ये इच्छा अपि अस्ति, ज्ञानमपि अस्ति। अस्मिन् दर्शनभागे त्रयाः किं पदार्थाः सन्ति। एकः अस्ति विभुः। विभुः इत्युक्ते बहु इन्फिनैट्। विभुः इति यस्य आकारः अनन्तः अस्ति, सः अस्ति विभुः। द्वितीयः अस्ति यस्य आकारः क्षम्यतां, द्वितीयः अस्ति परमाणु, यस्य आकारः मिनिमम् अस्ति। परमाणुः, अस्य आकारः मिनिमम् अस्ति। मनः, यथा मनः। तदनन्तरम् आगच्छति तृतीयः
यत् विभुः अपि नास्ति परमाणुः अपि नास्ति इत्युक्ते मिडल् सैज़् अस्ति, मिडल् आकारः अस्ति, तद् तत्रीतीयः वस्तु अस्ति अत्र। तर्हि ते वदन्ति परमाणुः अपि नित्यमस्ति, यत् मैक्सिमम् पासिबल् सैज़् अस्ति विभुः तदपि नित्यमस्ति, परमाणुः अपि अनन्तमस्ति, परन्तु यत् मिडल् सैज़् अस्ति ते सर्वदा तेषाम् उत्पत्तिः भवति, नाशं भवति इति मुख्यतः तेषां मतमस्ति। तदनन्तरमस्ति बौद्धानां मतं। ते वदन्ति एकः तत्त्वमपि सत्यं, विश्वमपि असत्यम्। यदि वयं पाश्चात्य दृष्टितः पश्यामः तर्हि शङ्करद्वैत तथा च बौद्धजनानां मतं समानमेव भासते। कदाचित् जनाः वदति अपि अद्वैत वस्तुतः बौद्ध फिलासफी बौद्धदर्शनमेव अस्ति, कदाचित् जनाः वदन्ति, परन्तु वस्तुतः किञ्चित् भेदः अस्ति तत्र। भेदः किमस्ति? बौद्धजनानां वदति यत् परमार्थसत्ता अस्ति तत् क्षणिकमस्ति। यथा समयः चलति, यदा वयं समयस्य खण्डं कुर्मः, कर्तुं एकः न्यूनतम खण्डं भवति। यथा 1 सेकेण्ड्, 1 निमिषः अस्ति, तस्य अर्धखण्डं कुर्मः, अर्धः निमिषं भवति, तस्य पुनः खण्डं कुर्मः, अर्धखण्डं कुर्मः, कर्तुं एकः अन्ततो गत्वा एकः अंशम् अवशिष्यते, तत् अंशः अस्ति क्षणिकः। ते वदन्ति तदेव सत्यमस्ति, तदेव परमार्थसत्ता अस्ति। डाट् सदृशः अस्ति, तत्तु सत्यमस्ति, तत् सत्यमस्ति, परन्तु यदा वयं भिन्नभिन्न क्षणानां योजनं कुर्मः, एकः लैन् निर्माणः, लैन् यत् अस्ति, लैन् अस्ति संसारः। एतत् क्षणिकं सत्ता अस्ति, क्षणिकस्य सत्तायाः यदि वयं योजनं कुर्मः तर्हि संसारः दृश्यते। तत् संसारः तु असत्यमस्ति, परन्तु यत् क्षण अस्ति तत्तु सत्यमस्ति इति मुख्यतः तेषामस्ति मतम्। एकः अन्यः भेदः अस्ति द्वयोः मध्ये। शाङ्करद्वैत निर्गुणब्रह्मस्य सत्ताङ्गीकुर्वन्ति, परन्तु ते स्वलक्षणस्य सत्ताङ्गीकरोति। स्वलक्षणम् इत्युक्ते यत् अहं पूर्वे उक्तवान्, परमसत्ता क्षणिकमस्ति इति एव स्वलक्षणम् अस्ति। तदनन्तरम् अस्ति एतत् किञ्चित् न्यूनं च रोचकमस्ति। अस्मिन् व्याख्याने चर्चा अस्ति भाषायाः किं सम्बन्धः अस्ति भाषायाः किं सम्बन्धः अस्ति ब्रह्मणः च जगतः। इदानीं भाषाः कथं किं सम्बन्धः अस्ति भाषायाः परमसत्तातः, अस्मिन् विषये किञ्चित् द्वौ मतौ सन्ति। प्रथमः मतं वदति यत् परमार्थसत्ता अस्ति तद्
भाषायां तस्य विवरणं कर्तुं वयं न शक्यः, वयं न शक्नुमः। अन्यत् मतं वदति यत् किमपि सत्यमस्ति, परमार्थसत्ता अस्ति, तस्य विवरणं वयं भाषासु कर्तुं शक्नुमः। प्रथमः मतं वदति, प्रथमं वदं वदति यत् यत् दृश्यते तत् व्यावहारिकसत्तायाम् आगच्छति, यत् यत् भाषासु वयं विवरणं कर्तुं शक्नुमः तत् व्यावहारिकसत्तायाम् आगन्तुं शक्यते, परन्तु यत् परमार्थसत्ता अस्ति तस्य विवरणं भाषासु कर्तुं न शक्नुमः। परन्तु एतद् द्वितीयं मतं वदति यत्किमपि अस्ति परमार्थसत्ता वा जगत् वा तस्य विवरणं वयं भाषायां कर्तुं शक्नुमः। ते वदन्ति यत्किमपि तत्त्वः अस्ति, वस्तु अस्ति, पदार्थः अस्ति, तस्मिन् किमस्ति, धर्मधर्मी भावः अस्ति। धर्मी अस्ति, यस्मिन् धर्मः अस्ति तदस्ति धर्मी। यथा घटः अस्ति धर्मी, घटे घटत्वमस्ति धर्मः। तर्हि भाषा मुख्यतः कथं कार्यं करोति? भाषा अस्माकं धर्मं दर्शयति। धर्मस्य दर्शनं कृत्वा वयं जानीमः अत्र धर्मी का अस्ति। यथा यथा घटः किमस्ति एतद् यदि कोऽपि पृच्छति तर्हि वयं किं कुर्मः? वयं घटस्य धर्मः वदामः। तर्हि सः तत् स्मृत्वा अन्यत् किमपि गच्छति तर्हि सः किञ्चित् पश्यति, तर्हि सः चिन्तयति अस्मिन् पदार्थे एव एषः धर्मः दृश्यते, अतः सः निर्णयं कर्तुं शक्नोति एषः एव घटः अस्ति। एवं भाषा कार्यं करोति। भाषा अस्माभिः लक्षणं ददाति, तस्य लक्षणं प्रयोगं कृत्वा वयं जानीमः किं पदार्थं किम् अस्ति, कथं भिन्नमस्ति इत्यादयः। तर्हि न्याय अनुसारेण एतद् द्वितीयं मतं न्यायस्य, एतद् अनुसारेण द्वौ प्रकारौ जगतौ सन्ति। एकः अस्ति सत्यं जगत्, यद् दृश्यते बाह्यजगत एकः अस्ति। द्वितीयः अस्ति अन्तः जगत। अन्तः जगत् यदस्ति तत्तु असत्यमस्ति। यत् अस्माकं मनसि अस्ति तत् जगतम् असत्यं, यत् बाह्ये दृश्यते तदस्ति सत्यं। यत् बाह्यमस्ति तत् ज्ञेयमस्ति, तत् वयं ज्ञातुं शक्नुमः। यत् तेषां एतत् दर्शनमस्ति, यत् ज्ञेयः अस्ति तत् अभिधेय अपि अस्ति। यत् वयं ज्ञातुं शक्नुमः तस्य वयं नाम अपि कर्तुं शक्नुमः। अभिधेय इत्युक्ते नाम कर्तुं शक्नुमः। इदानीं न्यायस्य अन्वयः कुत्र अस्ति? न्यायस्य अन्वयः अस्ति केवलं बाह्यजगति, न तु आन्तरिकजगति। इदानीम् अन्तः जगत् कथमस्ति? एतस्य अत्र विवरणमस्ति। न्यायस्य अन्वयः अत्र नास्ति। एषः वन्ध्यासुतो याति। वन्ध्यासुत इति यस्य महिलायाः सुतं भवितुं न शक्यते, सः अस्ति वन्ध्या। यदि वयं वदामः एषः वन्ध्यासुतो याति, तर्हि मनसि तु एतत् सम्भवति, परन्तु बाह्यजगति एतत् सम्भवितुं न शक्नोति। शशशृङ्गधनुर्धरः
इति शशशृङ्ग इति शश इत्युक्ते rabbit, शृङ्ग इति विषा horns, धनुर्धरः धनुर्धर इति यः धनुं धारयति सः धनुर्धरः। कोऽपि धनुः शशशृङ्गेन निर्मितुं न शक्नोति, यतोहि शशशृङ्ग एव सम्भवम् अस्ति, परन्तु आन्तरिकजगति कदाचित् स भवितुं शक्नोति। तर्हि भाषा किं करोति? भाषा आन्तरिकजगतस्य अपि प्रकटनं कर्तुं शक्नोति, बाह्यजगतस्य अपि प्रकटनं कर्तुं शक्नोति। परन्तु न्यायमध्ये वयं भाषायाः प्रयोगः केवलं जगतस्य उपरि कुर्मः। काव्येषु भाषायाः प्रयोगम् जगत् प्रकटनार्थमपि वयं कुर्मः। तथा च एतत् शाङ्करमतेन भाषा अपर्याप्तमस्ति सत्तायाः विवरणं कर्तुम्। तदनन्तरमस्ति न्यायवैशेषिकस्य मतानां विवरणं। न्यायः कथं भिद्यते वेदान्तात् इति विवरणमत्र अस्ति। न्याये वयं किं कुर्मः? वयं जगतः अनुभवं कुर्मः। तदनन्तरं वयं पदार्थं प्रति गच्छामः। अनुभव इत्युक्ते यत् दृश्यते, यत् श्रूयते इत्यादयः तस्य ग्रहणं वयं कुर्मः। तर्हि तस्य वास्तविकता किमस्ति इति वयं चिन्तनं कुर्मः। अतः अन्ततो गत्वा वयं तत्त्वानि किं किं सन्ति इति अन्ततो गत्वा वयं जानीमः इति अस्ति। अतः एतत् वयं वक्तुं शक्नुमः, न्यायमतेन वयं बहूनि तत्त्वानि दृष्ट्वा किञ्चित् सत्यं किमस्ति इति प्रति वयं गच्छामः। वेदान्तः किं करोति? वेदान्ते वयं प्रथमः उपनिषदं पठामः। तदनन्तरं वयम् अस्माकं ज्ञानं भवति, एतदेतत् तत्त्वमस्ति, ब्रह्म अस्ति, जगत् अस्ति, आत्मा अस्ति, जीवः अस्ति। तत् निधाय वयं जगत् पश्यामः। उपनिषदः उपनिषदि किमस्ति? प्रथमः वयम् अङ्गीकुर्मः यत् तत्र लिखितं। तदनन्तरं वयं जगत् तत् अनुसारेण पश्यामः। परन्तु न्याये भिन्नमस्ति। प्रथमः वयं जगत् पश्यामः, तत्र किं किम् अस्ति, तदनन्तरं वयं पदार्थस्य निर्णयं कुर्मः। एतत् किञ्चित् भिन्नं वर्तते तयोः मध्ये। न्यायमतेन मनुष्याणां प्रवृत्तिः त्रिविधा अस्ति। प्रथमा अस्ति प्रवृत्तिः इत्युक्ते इष्टं प्रति गच्छामः, अनिष्टं प्रति निवारणं कुर्मः। निवृत्तिः अस्ति यत्किमपि अस्ति तस्य निवारणम् इति अस्ति निवृत्तिः। प्रवृत्तिः इति वयं वक्तुं शक्नुमः संसारेषु यः बहु कार्यं कुर्वन्ति ते प्रवृत्ताः सन्ति। निवृत्तिः इत्युक्ते यः सर्वं त्यक्त्वा वनं गच्छति इत्यादयः वयं वक्तुं शक्नुमः निवृत्तिः। तृतीयः अस्ति औदासीन्यम् इति निर्वेदं। सः यः उदासी अस्ति तस्य निर्वेदमस्ति। तस्य किमपि प्रयोजनं नास्ति जगतः, अपि तु अन्यत् किमपि। एकः अन्यः विषयः अस्ति अत्र
न्यायमतेन यत्किमपि वयं कुर्मः तस्य प्रथमः स्रोतः अस्ति ज्ञानं। प्रथमः ज्ञानम् उत्पद्यते मनसि, तदनन्तरम् इच्छा उत्पद्यते, तदनन्तरं वयं कर्म कुर्मः इति त्रयः भवति: ज्ञानम्, इच्छा, कर्म। इदानीं किं भवितुं शक्यते? ज्ञानं भवति, कदाचित् तदनन्तरम् इच्छापि भवति, तदनन्तरं प्रवृत्तिरपि भवितुं शक्यते, औदासीन्यमपि भवितुं शक्यते। यतोहि जनाः जानन्ति संसारेषु यदा वैराग्यम् आगच्छति तदा औदासीन्यं भवति, कदाचित् निवृत्तिः अपि भवति। तर्हि सर्वं ज्ञानेन भवति इति न्यायस्य मतमस्ति। अतः यदि वयं मोक्षः इच्छन्ति तत् अस्माभिः ज्ञानं प्रति गन्तव्यम्। इदानीं एकः परम्परा अस्ति वैशेषिक, द्वितीयः अस्ति न्यायस्य। न्यायस्य परम्परा बहु प्राचीनं। न्यायसूत्रः इति महर्षि गौतमेन विरचितं। तदनन्तरं भिन्नभिन्नग्रन्थाः आगच्छन्ति। अन्ततो गत्वा गङ्गेशोपाध्यायेन तत्त्वचिन्तामणिः कृतं। तदस्ति न्यायस्य प्रमुखः ग्रन्थः। क्षम्यताम्, इनिशियेटर् तु अस्ति उदयनाचार्यः। तदनन्तरं गङ्गेशोपाध्यायेन किञ्चित् तस्य शोधनं कृत्वा नव्यन्यायस्य उत्थापनं कृतं। प्राचीनन्यायः यः आसीत् तत्र तत्प्रमेयप्रधानमासीत्। तत्र प्रमा मुख्यमासीत्, प्रमा इत्युक्ते ज्ञानं। परन्तु यः नवीनन्यायः अस्ति तस्मिन् मध्ये प्रमाणं मुख्यमस्ति। यथा प्रमाणेषु तेषाम् अधिकं विचाराः सन्ति। प्रत्यक्षप्रमाणं कथं भवति, अनुमानप्रमाणं कथं भवति। परन्तु प्राचीनन्यायमध्ये ज्ञानं किमस्ति, वस्तुतः प्रमा किमस्ति इति विश्लेषणम् अधिकमासीत्। एतद् न्याये एकः दर्शनः अस्ति, परन्तु तस्य अन्वयः सर्वत्र अस्ति। केवलं न्यायदर्शनेपि नास्ति, किन्तु सर्वत्र अस्ति। वेदान्ते अपि तस्य अन्वयः अस्ति, सांख्ये अपि तस्य अन्वयः अस्ति, योगे अपि तस्य अन्वयः अस्ति, सर्वत्र तस्य अन्वयः अस्ति। तर्हि वयं वदामः प्रदीपः सर्वविद्यानां, सर्वविद्येषु तस्य अन्वयः अस्ति। उपायः सर्वकर्मणाम्, आश्रयः सर्वधर्माणां, शाश्वत अन्वीक्षिका मता। एतद् न्यायस्य परिचयः। तदनन्तरं न्याय उपरि एव एतत् व्याख्यानमस्ति। न्यायमतेन यत्किमपि दृश्यते ब्रह्माण्डे तत् पदार्थमेव अस्ति। पदार्थं किमस्ति? पदार्थः अस्ति पदस्य अर्थः। यथा अस्ति वाच्यवाचकभावः। वाच्य अस्ति एकः अस्ति वाच्य, एक द्वितीयः अस्ति वाचक। वाचक अस्ति यस्य प्रयोगं कृत्वा वयं वाच्यस्य विवरणं कुर्मः। वाचकः अस्ति भाषा, वाच्य अस्ति अर्थः। रेफरेंट अपि रेफरेंट इति वक्तुं शक्नुमः। रेफरेंट अस्ति यस्य रेफर वयं जिसको हम पॉइंट आउट कर रहे हैं वो रेफरेंट है। येन वयं रेफर कुर्मः तदस्ति रेफर। क्षम्यतां, पुनः वदामि। एकः अस्ति लक्ष्यः, एकः अस्ति लक्ष्यः। लक्ष्यः अस्ति अर्थः। लक्षणमस्ति शब्दः, पदः।
वयं किं कुर्मः, वयं पदस्य प्रयोगं कृत्वा वयं लक्षणस्य प्रयोगं कृत्वा वयं लक्ष्यं प्रति गच्छामः। इदानीं पदार्थः द्विविधाः सन्ति, द्विविधः स्तः। एकः तु अस्ति भावः, द्वितीयः अस्ति अभावः। द्वौ अपि पदार्थः स्तः। भाव इत्युक्ते यस्य सत्ता अस्ति, अभाव इत्युक्ते यस्य सत्ता नास्ति। किन्तु किमस्ति, यत् भावः अस्ति तदपि वयं ज्ञातुं शक्नुमः, यत् अभावः अस्ति तदपि वयं ज्ञातुं शक्नुमः। यथा कोऽपि वदति एषः रक्तः पुष्पः, अत्र रक्तः पुष्पः नास्ति। वस्तुतः रक्तः पुष्पः नास्ति, परन्तु वयं एतत्तु अवगच्छामः यत् रक्तः पुष्पः नास्ति। अतः किञ्चित् अत्र ज्ञानम् अपि अस्ति। अतः अभावः अपि एकः पदार्थः अस्ति। किमर्थम्? अभावः सत्यमस्ति। यदि वयं वदामः रक्तः पुष्पः अत्र नास्ति, तर्हि एतद् वाक्यं सत्यमेव। तर्हि अत्र सत्ता अपि अस्ति, अभावस्य सत्ता अपि अस्ति। अतः अभावः अपि एकः पदार्थः अस्ति। एतद् वयं ज्ञातुं शक्नुमः। अतः नोयबल् अस्ति। एतस्य वयं भाषायां विवरणमपि कर्तुं शक्नुमः। अतः एतत् अभिधेयः अपि अस्ति। अतः द्वौ एव पदार्थौ स्तः। इदानीं भावः त्रिविधः अस्ति। एकः तु अस्ति अनन्त, यस्य आकारः अनन्तः अस्ति, तस्य नाम अस्ति विभुः। द्वितीयः अस्ति मिडल् सैज़्, मिडल् आकारः। तृतीयः अस्ति न्यूनतम आकारः, अस्य नाम अस्ति परमाणुः। एतत् प्रथमः तृतीयः द्वौ अनन्ताः सन्ति, क्षम्यतां नित्याः सन्ति। अतः एतयोः सदैव भावः भवति एव, परन्तु यः मिडल् आकारः भवति तस्य अभावः भवितुं शक्नोति। अतः द्वितीयः एव अनित्यमस्ति, प्रथमः तृतीयः सदैव नित्यम्। इदानीं सप्तपदार्थाः सन्ति। 1 2 3 4 5 6 7। भावमध्ये आगच्छति 6 पदार्थाः, अभावे आगच्छति एको एव पदार्थः अभावः। भावः मध्ये आगच्छति द्रव्यः, गुण, कर्म। द्रव्य किमस्ति? गुणस्य कर्मस्य आश्रयः अस्ति द्रव्यः। गुणः किमस्ति? यत् द्रव्ये वयं द्रष्टुं शक्नुमः तदस्ति गुण। यथा एकः पुष्पमस्ति द्रव्यः, तस्य रूपम् अस्ति रक्तवर्णः, रक्तवर्ण इति गुणमस्ति। तस्य आकारः, तस्य सुगन्धः इत्यादयः गुणेषु आगच्छति। कर्म अस्ति मूवमेंट, वयं वक्तुं शक्नुमः। यदि कर्म पञ्चविधा अस्ति, यथा उत्क्षेपणं, प्रसारम्, आकुञ्चनम् इत्यादयः। यथा यदि द्रव्यं चलति तर्हि वयं वदामः अस्य द्रव्ये कर्म अस्ति। अन्यदस्ति सामान्यं। सामान्यम् इत्युक्ते जातिः। घटस्य जातिः अस्ति घटत्वम्, एतदपि एकः भावः। तदनन्तरमस्ति विशेषः। द्वौ भिन्नौ पदार्थौ कथं भिन्नमस्ति तस्य उत्तरं न्याय ददाति। तस्मिन् मध्ये विशेषः किञ्चित् पदार्थः अस्ति, अतः ते भिन्नाः सन्ति। समवाय इति अपि एकः अन्यः पदार्थः। समवाय इत्युक्ते एकः सम्बन्धः अस्ति, यस्य वयं एकः इन्हेरेण्ट् रिलेशन्शिप्, पर्मनेण्ट् रिलेशन्शिप् अस्ति। यथा रक्तः पुष्पः, पुष्पात् वयं तस्य रक्तवर्णस्य पृथक् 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 न कर्तुं शक्नुमः। अतः तत् समवायसम्बन्धः अस्ति। यथा घटस्य रूपमस्ति, यस्य
यथा एकः घटः अस्ति, तस्मिन् तस्मिन् मध्ये किमपि जलमस्ति, जलस्य जलस्य वयं निष्कासं कर्तुं शक्नुमः, अतः ज ज जलघटयोः समवायसम्बन्धः नास्ति, यतोहि तस्य सेपरेशन् वयं कर्तुं शक्नुमः, परन्तु यत् घटस्य रूपः अस्ति तद् घटेन वयं भिन्नं न कर्तुं शक्नुमः, अतः घट घटरूपयोः समवायः अस्ति, परन्तु घट जलयोः समवायः नास्ति, तत्सम्बन्धं संयोगः सम्बन्धः अस्ति। एकः अन्यः सम्बन्धः अस्ति अवयवी अवयवः सम्बन्धः। अत्र यत् अत्र अस्ति तत् वयं पूर्वे पठितवन्तः त्यजामि। तदनन्तरम् अस्ति गुण किमस्ति, क्रिया किमस्ति, एतत् वयं जानीमः। तदनन्तरम् अस्ति आत्मा। आत्मा किमस्ति, मनः किमस्ति, एतद् विवरणमस्ति। अत्र किञ्चित् भिन्नमस्ति। वेदान्तानुसारेण आत्मा ज्ञानस्वरूपमस्ति, परन्तु न्यायमतेन आत्मा ज्ञानस्य आश्रयः अस्ति, न तु ज्ञानम् अस्ति वस्तुतः। अत्र स्लैड्स् नास्ति, तर्हि अत्रैव पश्यामः। आम्, एतत् सम्यक्। तर्हि न्यायः वदति आत्मा चेतनः अस्ति। चेतना किमस्ति, यत् चेतन इत्युक्ते कॉन्शियस। आत्मनि चैतन्यत्वमस्ति, आत्मनि चेतनत्वमस्ति, अतः आत्मा चैतन्यं न भवितुं शक्नोति। द्वौ अत्र द्वौ पदार्थौ स्तः। एकः अस्ति चेतन, एकः अस्ति चैतन्यं। तस्मिन् किञ्चित् भेदः वर्तते। एकमस्ति चैतन्यं। चैतन्यम् इत्युक्ते चेतनस्य भावः चैतन्यम्। अस्य परनामस्ति ज्ञानं। ज्ञानस्य परं नामस्ति न्याये बुद्धिः। न्याय किं वदति, वेदान्तः किं वदति, वेदान्तः वदति एतत् सर्वम् आत्मा आत्मा अस्ति, ज्ञानस्वरूपं चैतन्यस्वरूपम् आत्मा। परन्तु न्याय वदति आत्मा एतस्य आश्रयः अस्ति, न तु वस्तुतः एतत् समानमेव अस्ति। आत्मा आश्रयः अस्ति, आत्मा अस्ति अधिकरणम्, एतदस्ति आधेयः। अतः यत्किमपि ज्ञानमस्ति तत् आत्मनि अस्ति, यत्किमपि सुखमस्ति तत् आत्मनि अस्ति, यत्किमपि दुःखमस्ति, इच्छा अस्ति तत् आत्मनि अस्ति। आत्मा अस्ति चेतनः। मनः किमस्ति, मनः अस्ति यत्र केवलम् एकः ज्ञानमेव भवति एकस्मिन् क्षणे, तद् अस्ति मनः। एकमस्ति आत्मा, एकः पदार्थः अस्ति आत्मा,
अन्यत् पदार्थः अस्ति, एतद् द्रव्यमस्ति मनः, मनः अपि द्रव्यं। तदनन्तरमस्ति इन्द्रियः, इन्द्रियः, इन्द्रियः अर्थेन संयुज्यते। अर्थ इत्युक्ते विषयाः यथा शब्दस्पर्श, शब्दस्पर्शरसगन्ध, एतद् बाह्यजगत् अस्ति, एतदस्ति बाह्यजगतः, एतदस्ति आन्तरिक जगत्। इन्द्रियस्य सम्पर्कः अस्ति अर्थैः सह। तत्र इन्द्रियः मनसा संयुज्यते, तदनन्तरं मनः आत्मनः संयुज्यते। एतदस्ति सामान्यतः ज्ञानस्य धारा न्यायमतेन। अत्र एकः अन्यः विषयः अस्ति, ज्ञानं किमस्ति। ज्ञानमस्ति प्रमा, क्षम्यतां, ज्ञानमेकः अस्ति। अत्र वयं किञ्चित् पुस्तकं द्रष्टुं शक्नुमः। ज्ञान द्विविधा अस्ति, एकः तु अस्ति स्मृतिः, द्वितीयः अस्ति अनुभवः। व्यवहार हेतुः ज्ञानं बुद्धिः। ज्ञानं किमस्ति, ज्ञानस्य परिभाषा अस्ति पूर्वे मया उक्तं, प्रथमः ज्ञानम् उत्पद्यते, तदनन्तरम् इच्छा उत्पद्यते, तदनन्तरं कर्म भवति। अतः अत्र लिखितं ज्ञानं व्यवहारस्य हेतुः अस्ति इति ज्ञानस्य परिभाषा अस्ति। तदेव बुद्धिः अस्ति, समानमस्ति ज्ञानं बुद्धिः भिन्नो नास्ति। ज्ञानम् इदानीं द्विविधा अस्ति, स्मृतिः अनुभवः। स्मृतिः अनुभवः। प्रथमं वयम् अनुभवं पश्यामः। अनुभवः अस्ति, द्विविधः अनुभवः अस्ति। एकः अस्ति यथार्थानुभवः, यथार्थ इत्युक्ते यत् वस्तुतः अस्ति तदैव वयम् अवगच्छामः, यथार्थानुभवः। द्वितीयः अस्ति अयथार्थानुभवः। अयथार्थानुभवः इति यत् नास्ति परन्तु वयं चिन्तयति एतदस्ति, यथा मरुभूमौ जलं वस्तुतः नास्ति परन्तु दृश्यते, अत्र अस्ति। यथार्थानुभवस्य नाम अस्ति प्रमा, अयथार्थानुभवस्य नाम अस्ति भ्रमः। स्मृतिः अस्ति यत् पूर्वे अस्माभिः अनुभवः कृतः, तस्य पुनः स्मरणमस्ति, अनुभवस्य पुनः स्मरणमस्ति स्मृतिः। अस्ति संस्कारमात्रजन्यं ज्ञानं स्मृतिः। संस्कारः अस्ति यदा वयम् अनुभवं कुर्मः तर्हि तत्र किञ्चित् आत्मनि संस्कारः भवति। अस्मिन् कारणात् यथा वयम् एकः पुष्पं पश्यामः तर्हि पुष्पं तु नष्टं भवति किञ्चित् कालानन्तरं, परन्तु तस्य अनुभवः यदस्ति तत् संस्काररूपेण मनसि अपि तु आत्मनि तिष्ठति। तद् अनुभवः अस्ति यत् आत्मनि तिष्ठति, सः अस्ति संस्कारः। तत् संस्कारः कदाचित् पुनः आगच्छति, तर्हि वयं
तत् पुष्पं पुनः स्मरणं कुर्मः, तस्य अनुभवः पुनः आगच्छति। वस्तुतः अनुभवं तु नागच्छति, परन्तु एवं प्रतीयते यत् वयं पुनः तत् पुष्पम् अनुभवामः, तस्य नामस्ति स्मृतिः। अतः संस्कारमात्रजन्यं ज्ञानमस्ति स्मृतिः। तत् भिन्नं ज्ञानम् अनुभवः। स्मृतेः भिन्नमस्ति अनुभवः। अनुभवः द्विविधः अस्ति, यथार्थः अनुभवः, अयथार्थ अनुभवः। तदनन्तरम् अस्ति एतत् वयं चर्चा कुर्मः तस्य। तर्हि अस्ति शब्दप्रमाण। शब्दप्रमाण किमस्ति? आप्तवचनमस्ति एकः। चतुर्विधा प्रमाणानि सन्ति। प्रत्यक्षप्रमाण, अनुमान प्रमाण, प्रमाण, शब्दप्रमाण। शब्दप्रमाण किमस्ति? यदि कोऽपि विश्वसनीयः जनः किञ्चित् वदति, तदस्ति आप्तवचनं। तत् सत्यमस्ति, तत् सत्यमस्ति, एतद्वयम् अङ्गीकुर्मः, तदस्ति शब्दप्रमाणम्। किमपि प्रमुखः नास्ति, वयं पूर्वे एव सर्वं कृतवान्। शब्दप्रमाणम् आप्तवाक्यमस्ति, समानमेव। अत्र प्रश्नाः आगच्छन्ति। शक्तिः किमस्ति? शब्दार्थयोः सम्बन्धः शक्तिः अस्ति। वाक्यस्य न्यूनतमभागः किमस्ति वयं जानीमः, पद अस्ति। अत्र किमस्ति? शब्दः किमपि टेक्निकल वर्ड नास्ति, केवलं पद अस्ति, वाक्यमस्ति। अतः शब्दस्य प्रयोगं वयं सामान्यतः कुर्मः। अतः पद एव सम्यक् उत्तरमस्ति, न तु शब्द। आकाङ्क्षा किमस्ति? वयं जानीमः, एक्स्पेक्टेन्सी अस्ति। तर्हि साधारणम् अस्ति। अत्र वयं पूर्वे पठामः एतत्, पठितवन्तः एतत्। तदनन्तरम् आगच्छति साङ्ख्यः। साङ्ख्यः अपि बहु सरलम् एव अस्ति। 5 निमिषेभ्यः वयं पठितुं शक्नुमः। अस्तु, साङ्ख्यः पठामः। साङ्ख्यः किं वदति? एकः मुख्यतः त्रयः किञ्चित् अस्ति। 25 तत्त्वानि वस्तुतः सन्ति। 25 तत्त्वानि सन्ति। देवनागरी कार्यं न कुर्वन्ति। अस्तु, 25 चिन्तयामः। कुत्रचित् सचित्रमस्ति, तर्हि सम्यक् भवति। मुख्यतः 25 तत्त्वानि अत्र साङ्ख्येषु वर्तन्ते। एतत् चित्रं समीचीनमस्ति। साङ्ख्ये किमस्ति? मूलः प्रकृतिः अस्ति। मूलप्रकृतेः नामस्ति अविकृतिः। प्रकृतौ सत्त्वरजस्तमस एतेषां गुणानां सामान्यमस्ति, वैषम्यं नास्ति। यावत् सत्त्वमस्ति तावत् रजमस्ति, तावत् तमः अपि अस्ति। किञ्चित्
कोलाहलं नास्ति, सम्यक् तिष्ठन्ति, तर्हि किं भवति? अन्यत् तत्त्वमस्ति पुरुषः। पुरुषः यदा एतत् मूलप्रकृतिं प्रकाशयति, तर्हि एतस्य मूलप्रकृतेः परिवर्तनं भवति, तथा महत् आगच्छति। महत् इत्युक्ते बुद्धिः, महत् अपि एकः तत्त्वमस्ति। तर्हि बुद्धेः किं भवति? बुद्धेः अहङ्कार आगच्छति। एतत् सर्वं किमस्ति? एकः जीवे एतत् सर्वं भवति। सृष्टेः प्रक्रिया तु भिन्नमस्ति, परन्तु एतत् वस्तुतः अस्माकं अस्माकं जीवे किं किं भवति इति विवरणमस्ति। यदि साङ्ख्यस्य मुख्यं प्रयोजनं किमस्ति तत् अहम् अनन्तरं वदामः। तर्हि महत् आगच्छति, तदा अहङ्कारः आगच्छति। अहङ्कारात् एतत् चत्वारः आगच्छन्ति, पञ्चज्ञानेन्द्रिया, पञ्चकर्मेन्द्रियः, मनः, तथा पञ्चतन्मात्राः। ज्ञानेन्द्रियः सन्ति यस्मात् वयं ज्ञानं प्राप्नुमः, यथा श्रोत्र नेत्र घ्राण त्वक् रसना इति पञ्च अस्ति। कर्मेन्द्रियः अस्ति यस्मात् वयं कर्म कुर्मः, वाक् पाणि पाद पायु उपस्थ इति पञ्च कर्मेन्द्रियः। तदनन्तरमस्ति मनः, तदनन्तरमस्ति पञ्चतन्मात्राः। पञ्चतन्मात्राः इत्युक्ते शब्द स्पर्श रस गन्ध, शब्दस्पर्श एकः अन्य अपि अस्ति, रूप अस्ति। शब्द स्पर्श रस गन्ध रूप। तदनन्तरं किमस्ति? एतत् पञ्चतन्मात्रेभ्यः पञ्चमहाभूतानि भवन्ति, आकाश वायु तेज जल पृथ्वी। एतत् पञ्च अस्ति, एतदपि पञ्च अस्ति, एतदपि पञ्च अस्ति, एतदपि पञ्च सन्ति। तर्हि विंशतिः, मनः एकविंशतिः, अहङ्कारः द्विविंशतिः, महत् त्रिविंशतिः, एतत् मूलप्रकृति इति चतुर्विंशतिः, पुरुषः पञ्चविंशतितमः, अतः आहत्य पञ्चविंशतिः तत्त्वानि सन्ति। इदानीं साङ्ख्यस्य प्रयोजनं किमस्ति? साङ्ख्यः मुख्यतः वदति दुःखत्रय अभिघातात् ज्ञासात्, एतत् त्यक्तामः, परन्तु मुख्यतः किं वदति साङ्ख्य? यद् दुःखमस्ति, त्रयः दुःखं त्रिविधमस्ति, आध्यात्मिकदुःखम्, आदिभौतिकदुःखम्, आदिदैविकदुःखं। तेषां निवारणार्थं वयं किं कुर्मः? तस्य निवारणं वयं वयं व्यक्त अव्यक्त ज्ञविज्ञानात् कर्तुं शक्नुमः। व्यक्त किमस्ति? यद् दृश्यते तद् व्यक्तमस्ति। एतानि पञ्च महाभूतानि, मनः, पञ्चकर्मेन्द्रियाः, पञ्चज्ञानेन्द्रियाः, एतत् सर्वं व्यक्तमस्ति। अहङ्कार मन महत्, एतदपि व्यक्तमस्ति। एतदस्ति मूलप्रकृतिः अस्ति अव्यक्तं। तर्हि तित्रिः अस्ति पुरुषः। तर्हि साङ्ख्यः वदति व्यक्त अव्यक्त ज्ञविज्ञानात्, अर्थात् व्यक्तपदार्थः किं किम् अस्ति, अव्यक्तपदार्थः किं किम् अस्ति। ज्ञ इत्युक्ते पुरुषः किमस्ति, एतद् यदि वयं जानीमः तदा अस्माकं मोक्षः भवति। प्रकृत्योः विवेकात् मोक्षं भवति इति साङ्ख्यस्य प्रमुखः मतमस्ति।
दुःखं त्रिविधम्। आध्यात्मिक इत्युक्ते आध्यात्मिक द्विविधमस्ति। एकः अस्ति मानसिक दुःखं, द्वितीयः अस्ति शारीरिक दुःखं। मानसिक इत्युक्ते मानसिक दुःखं शोकं, वेदना इत्यादयः। शारीरिक दुःखमस्ति बुभुक्षा, पिपासा इत्यादयः। आदिभौतिक अस्ति यथा अन्ये जीवेभ्यः यत् पीडा वयम् अनुभवामः, अन्यत् पशुभ्यः यत् पीडा अनुभवामः तत् आदिभौतिक। अधिदैविक अस्ति यथा भूकम्पः आगच्छति, बहुवर्षा भवति, सामायिन आगच्छति इत्यादयः। तर्हि इदानीं दुःखस्य निवारणं कथं भवितुं शक्नोति? एकः तु अस्ति वयं वेदस्य अनुपालनं कुर्मः। अन्यत् अस्ति वयं लौकिक उपायः कुर्मः। एतत् अत्र समस्या किमस्ति? लौकिक उपायाः तेषां सीमा अस्ति, अतः ते आत्यन्तिक नास्ति, ते सम्पूर्णतया दुःखस्य निवारणं कर्तुम् अशक्यः। द्वितीयः अस्ति यज्ञाः। सांख्यः वदति यज्ञाः इत्यादयः अपि अन्तिमः उपायः नास्ति। यतोहि समस्या किमस्ति? समस्या अस्ति वेदे किं समस्या अस्ति? यत् स्वर्गः वयं प्राप्नुमः तस्य क्षयमपि अस्ति किञ्चित् कालानन्तरम्। अतः यावत् कालात् वयं स्वर्गे तिष्ठामः तावत् अतिशय चिन्ता अस्ति। अतिशयः किमस्ति? यथा वयं स्वर्गे गच्छामः तर्हि स्वर्गे अपि भिन्नभिन्नस्तराः सन्ति। केचित् जनाः अस्माकम् उपरि स्वर्गे तिष्ठति, केचित् जनाः अस्माकम् अधः सन्ति। तत्र मान अपमान लोभ इत्यादयः तत्रापि सन्ति। अतः तत् अन्तिमः उपायः नास्ति, तदनन्तरमपि दुःखमस्ति। अतः वेदोक्त ये दुःखनिवारणस्य उपायः अस्ति तदपि बहु सम्यक् नास्ति। अतः सांख्यः वदति व्यक्त अव्यक्तज्ञ विज्ञानमेव दुःखस्य अन्तिमः निवारणमस्ति। व्यक्त अव्यक्त, व्यक्त अस्ति व्यक्त प्रकृतिः, अव्यक्त अस्ति मूल प्रकृतिः। व्यक्त इत्युक्ते यदा मूल प्रकृतौ किञ्चित् चलनं भवति तर्हि तदस्ति व्यक्त। यथा प्रकृतिः बीजरूपेण तिष्ठति तदस्ति अव्यक्त प्रकृतिः। पुरुषः अस्ति साक्षी, यत् किमपि न करोति। सांख्यानुसारेण पुरुषः किमपि न करोति, केवलं प्रकाशरूपः अस्ति। एतत् प्रकाशरूपेण अव्यक्तः व्यक्तं परिवर्तयति। यदि वयं जानीमः पुरुषः अकर्ता अस्ति, किञ्चित् सम्बन्धः नास्ति तस्य प्रकृतेः, तदा अस्माकं मोक्षः भवति। एतदेव पूर्वे मया उक्तं। मूलप्रकृतिः अस्ति, तदनन्तरं महत्, तदनन्तरम् अहङ्कारः, ज्ञानेन्द्रियः, कर्मेन्द्रियः, मनः, तन्मात्रः, तदनन्तरं महाभूतः। एतद् ज्ञानेन्द्रियः, कर्मेन्द्रियः, मनः, महाभूतः, एतद् षोडश अस्ति विकाराः। एतस्य नाम अस्ति विकाराः। एतद् तन्मात्रः, अहङ्कारः, महत्, एतत् सप्त अस्ति, सप्त सन्ति। विकृतिः, एतत् विकार इत्युक्ते सम्पूर्णतः एताः विकाराः सन्ति, परन्तु एतत् किञ्चित् आन्तरिकमस्ति। तन्मात्रान्तरिकम्, अहङ्कारान्तरिकं, महत् किञ्चित् आन्तरिकम् अस्माकम् अन्तरे तिष्ठति सम्पूर्णतया। सः तत्र किञ्चित् पुरुषस्य स्पर्शम् अधिकमस्ति, अतः पूर्णतया विकाराः न सन्ति, परन्तु
एतत् पंचभूतानि मनः कर्मेन्द्रियज्ञानेन्द्रियत्रम् एतत्तु साक्षात् विकाराः सन्ति। मूलप्रकृतौ त्रयः गुणाः सन्ति सत्त्वं रज तमस्। सत्त्वम् इत्युक्ते प्रकाशरूपं, प्रकाशरूपता या अस्ति तत् सत्त्वं। रजः इत्युक्ते प्रवृत्तेः निमित्तमस्ति, अस्माकं योजयति भिन्नभिन्नभोगेषु। तमः अस्ति विषादः, शोकः इत्यादयः, तत्र ज्ञानस्य अभावः अस्ति तमसि। तदनन्तरमस्ति पूर्वमीमांसा, एतत् अन्तिमः विषयः। मीमांसा किमर्थम् आगच्छति? पूर्वे वयं पश्यामः वेदस्य विभागः कथमस्ति। संहिता अस्ति, ब्राह्मणः अस्ति, अरण्यकः अस्ति, तदनन्तरमस्ति उपनिषत्। उपनिषदः विवरणं तु वेदान्तः करोति, परन्तु संहिता, ब्राह्मण, अरण्यक इति बहु क्लिष्टमस्ति, तस्य विवरणं मीमांसा करोति। किमर्थं मीमांसायाः अपेक्षा अस्ति? किमासीत् यत् त्रयः यत् किञ्च पूर्वे काले किम् अभवत्? जनाः बहूनि यज्ञाः कुर्वन् आसीत्। तदा किञ्चित् जनाः यथा बौद्धजनाः, जैनजनाः, चार्वकाः, तेषाम् आक्षेपः अभवत्, किमर्थं भवन्तः एतत् अनुपालनं कुर्वन्ति, यतोहि वेदेषु किञ्चित् समस्या अस्ति। समस्या किमस्ति? किञ्चित् वाक्यानि नर्थकत्वं बोधयति, यथा हुम् अस्ति, फट् अस्ति, तस्य अर्थः एव नास्ति, अतः ते वदन्ति अनर्थकमस्ति वेदवाक्य। द्वितीय आक्षेपः ते कुर्वन्ति, वेदः वाक्यः दुर्बोधः अस्ति, बहु क्लिष्टमस्ति। तृतीयं ते वदति सन्दिग्धमपि अस्ति, एतत् कुर्मः न कुर्मः, विरोधः अपि कदाचित् भवति। क्षम्यतां, विरोधः तु अन्यत् अत्र आगच्छति, सन्दिग्धमस्ति एतत् तेषाम् आक्षेपः। तत्र ते एतदपि वदन्ति, वेदः उन्मत्तप्रलापः करोति। यथा वेदः वदति वृक्षः सत्रमासत, वृक्षः यज्ञः करोति इति वदति वेदः, तत् सम्यक् न भासते, अतः ते वदन्ति वेदः उन्मत्तप्रलापः करोति, उन्मत्तप्रलापं करोति। अन्य आक्षेपः अस्ति विगीतत्व, कॉन्ट्रडिक्टरी स्टेटमेंट्स अस्ति, विरोधी वाक्यानि सन्ति वेदेषु। तत्र किम् अभवत्? पूर्वमीमांसा एकः मतम् आगतं वेदरक्षणाय। पूर्वमीमांसानुसारेण यत्किमपि अत्र लिखितं तस्य प्रोटेक्षनार्थं ते किञ्चित् एकः शैली निर्मितवान्। कथमस्य संरक्षणं कुर्मः वयं एते नास्तिकेभ्यः कथं संरक्षणं करणीयम् अस्माकं वेदस्य, अतः ते तत् निर्मितवान् पूर्वमीमांसा। पूर्वमीमांसायाः मुख्यः अंशः किमस्ति? ते वदन्ति वेदाः अपौरुषेयमस्ति। किमस्ति? यत् पुरुषेण निर्मितमस्ति तस्मिन् किञ्चित् त्रुटयः अवश्यमेव भवति, परन्तु वेदः तु अपौरुषेयमस्ति, अतः वेदेषु कोऽपि स्वतः प्रमाणमस्ति, तस्मिन् संशयः न भवेत् अस्माकम् इति तेषां किञ्चित् तेषां बेसिक् मुख्याः पॉइंट्स बिन्दवः सन्ति।
ते वदन्ति ईश्वरः भवितुमपि शक्नोति, न भवितुमपि शक्नोति, ईश्वरस्य अपेक्षा नास्ति अत्र। यथा साङ्ख्ये ईश्वरः नास्ति, तदपि साङ्ख्यः आस्तिकदर्शनमस्ति। अतः ईश्वरस्य अपेक्षा नास्ति वेदेषु, ते वदन्ति। ईश्वरं विना अपि वेदं सम्यक्, वेदस्य वयम् अनुपारणं कर्तुं शक्नुमः। ते वदन्ति सर्वे ये के वाक्यानि सन्ति, यानि कानि वाक्यानि सन्ति, तस्य अर्थः अस्ति किञ्चित् वाक्यानि तेषामनुसारेण कर्म एव प्राधान्यमस्ति। वेदस्य प्रयोजनं कर्म एव अस्ति। धर्मः केवलं वेदात् ज्ञातुं शक्नुमः वयं। धर्मः किमस्ति, यस्मात् जनानाम् उद्धारणं भवति। इदानीं कर्म त्रिविधः अस्ति, नित्यं, नैमित्तिकं, काम्यं। नित्यं यत् अस्माभिः सर्वदा करणीयं। नैमित्तिकं यत् कालं दृष्ट्वा, यथा उपनयनं, विवाह इत्यादयः, तादृशकर्मः नैमित्तिकं। किञ्चित् निमित्तमस्ति, तदेव करणीयं। तदनन्तरमस्ति काम्यकर्म। यदि वयं किञ्चित् इच्छामः तर्हि किं करणीयं, तर्हि काम्यकर्म करणीयं। तर्हि मीमांसायाः प्रमुख उद्देश्य अस्ति वेदस्य रक्षणं। वेदस्य प्रमुखः प्रयोजनमस्ति यागः। यागेषु किं किं भवति, बहु प्रश्नाः सन्ति। कथं करणीयं, किं देवतां प्रति करणीयं, कस्मिन् काले करणीयम् इत्यादयः। तस्य विवरणं पूर्वमीमांसा सम्यक्तया ददाति, सर्वेषु प्रश्नानाम् उत्तरं ददाति। मीमांसा दर्शनस्य मुख्यः ग्रन्थः अस्ति जैमिनी मीमांसा सूत्र। एतत् जैमिनी ऋषिना कृतं। तस्मिन् उपरि शबरस्वामिनः भाष्य अस्ति, शाबरभाष्य। तस्मिन् शाबरभाष्यम् उपरि अस्ति कुमारिल भट्टस्य 3 व्याख्यानाः। तर्हि प्रभाकरमिश्र अपि किञ्चित् शाबरभाष्यस्य उपरि एकः बृहति इति नामकग्रन्थः कृतवान्। मुख्यतः 3 मताः सन्ति, अस्मिन् भागाः सन्ति मीमांसायाः। एकः अस्ति भाट्टमीमांसा, प्रभाकरस्य मीमांसा, कुमारी मिश्र। एतत् दर्शनीयं किमस्ति, वस्तुतः सम्यक् नास्ति इति भाति। वेदवाक्या 5 सन्ति, विधि, मंत्र, नामधेय, निषेध, अर्थवाद। अर्थवाद इत्युक्ते अत्र किञ्चित् वास्तविकता नास्ति, केवलं स्तुतेः करणार्थं वयं एतद् वदामः। यथा वयं वदामः अग्निः एव, एतस्य उदाहरणम् अग्रे पश्यामः। निषेधः इत्युक्ते यत् अस्माभिः न करणीयं, तत् निषेधवाक्यं। विधिः इत्युक्ते वयं किं करणीयं, कथं करणीयम् इति विधिवाक्यं। मन्त्रः इत्युक्ते यत् कंटेंट, मेन कंटेंट वेदस्य अस्ति, किं मंत्र, तदस्ति मंत्र। नामधेयं इति अहं न सम्यक्तया पठितं वस्तुतः। तर्हि अहं चिन्तयामि भवन्तः एतद् स्वयं पठितुं शक्नुमः।
मया तु एतत् सर्वं त्यक्तवान् किञ्चिदेव पठितम्। अत्र अन्ते एग्ज़ाम् मध्ये चॉइसेस् अस्ति, अतः यदि पूर्वमीमांसा अपि त्यजामः तर्हि किञ्चित् समस्या नास्ति, सम्यक् अङ्काः आगच्छन्ति। क्विज़् अपि सामान्यम् एव अस्ति, किमपि क्लिष्टं नास्ति अत्र। स्लैड्स् दृष्ट्वा एव कर्तुं शक्नुमः सर्वे क्विज़् क्विज़स्य उत्तराणि। अस्तु, इदानीं समापयामि। हरि ओम्।